कश्चित् पुरा मन्त्रमुदीर्य गायत्री इति प्रसिद्धं दितिजोरुणाख्यः चिराय कृत्वा तप आत्मयोनेः प्रसादितादापवरान् पूर्वान् स्त्रीपुंभिरस्त्रैशरणे द्विपादैः चतुष्पदैश्चाप्युभयात्मकैश्च अबध्यतां देवपराजयञ्च लब्ध्वा सदृप्तो दिवमाससाद व्रणेजिता दैत्यभयेन लोकपालैः सह स्वस्वपदानि हित्वा देवादृता प्राप्य शिवं रिपूणां सम्यग् वधोपायमचिन्तयंश्च तदा भवत्काप्यशरीरिणी वाग् भजेत देवीं शुभमेव स्यात् दैत्योरुणो वर्धयतीह गायत्री उपासनेनात्मबलं त्वदृश्यम् यद्येष तं मन्त्रजपं जहाति स दुर्बलः साध्यवधोऽपि च स्यात् एवं निशम्य त्रिदशैः प्रहृष्टैः अभ्यर्थितो देवगुरुः प्रतस्थे स प्राप दैत्यं यतिरूपधारी प्रत्युद्गतो मन्त्रजपातिसक्तं स्मितार्द्रमूचे कुशली स बन्धु मित्रो भवान् किं जगदेकवीर दैत्यस्य ते मन्त्रजपेन किम्